हरि ओम मृत्युंजय महादेवा त्राहि मां शरणागतं जन्म मृत्युजरा व्याधि पीडितं कर्म बंधनै शिवा काशी शिवा काशी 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 शिवा शिव त्राहि मां पार्वतीनाथ सर्वपापहरो हर हरि ओम गणानां त्वा गणपतिगुं हवामहे प्रियाणां त्वा प्रियपतिगुं हवामहे निधीनां त्वा निधिपतिगुं हवामहे वसो मम आहमजानि गर्भधमात्मजासि गर्भधं गायत्री त्रिष्टुजगतनिष्ठुपङ्क्त्या सह बृहत् स्नेहा ककुप्सूचीभिः सम्यन्तद्वा द्विपदा जाश्च त्रिपदा स्त्रिपदा जाश्च चतुर्पदाः विच्छन्दाजाश्च तच्छन्दाः सूचीभिः सम्यन्तद्वा सहस्तोमाः सा छन्दस आवृतः सा प्रमारेखया सप्तदेव्याः पूर्वेखां पन्थामनुदिशधीरा अन्बाले भीरे रथ्यो नरस्विन्न जज्जाग्रतो दूरमुदयति दैवन्ता दुसुप्तस्य तथैवैते दूरङ्गमं ज्योतिकाञ्ज्योतिरेकन्तन्मे मनः शिवसङ्कल्पमस्तु येन कर्मण्यपशो मनीखिनो जन्यकणपन्ति विदते कुधीराः यदा पूर्वं क्षमन्तः प्रजानां तन्मे मनः शिवसङ्कल्पमस्तु यत्प्रज्ञानमुत चेतोद्धृतिश्च ज्योतिरन्तरमृतं प्रजासु यस्मान्नरते किञ्चन कर्म क्रियते तन्मे मनः शिवसङ्कल्पमस्तु येनेदं भूतं भुवनं भविकत्परिगृहीतमृतेन सर्वं येन जन्यस्तायते सप्तहोता तन्मे मनः शिवसङ्कल्पमस्तु यस्मिन् मृतः सामयोग्यस्मिन् प्रतिष्ठिता रतनाभाविवाराः यस्मिंश्चित्तग्गु सर्वमोतं प्रजानां तन्मे मनः शिवसङ्कल्पमस्तु सुखारतिरस्वानि भजन्यनुक सुखारतिरस्वानि भजन्मनुख्यान्नीयतेभिः सुगर्भादिनैव हृत्प्रातिष्ठन् जादाजीरञ्जविष्टं तन्मे मनः शिवसङ्कल्पमस्तु हरि ओम सहस्रतीरगा पुरुगः सहस्राक्षः सहस्रपात स भूमिगो सर्वतस्प्रतवात्यातुष्टदशाङ्गुलं मा पुरुगये वेदगो सर्वं जद्भूतं च भाव्यं उदमृतत्वस्यैतानो जदन्येनातिरोहति एतावानस्य महिमातो जायांश्च पुरुगः पादोस्य विश्वाभूतान् त्रिपादस्यामृतं दिवेत्रपादोर्ध्वौदयत्पुरुगः पादोस्यैहा भवत् पुनः ततो विग्वं विक्रामत्शासनानशने अभि ततो विराड जायत विराजो अभिपूरुखः सजातो अत्यर्ष्यत पश्चात् भूमिमतो पुरः तस्माद्दन्याः सर्वभूतः सम्भृतं प्रकदाज्यं पशोस्नाव चक्रे वायव्यानारण्या ग्राम्याश्च ये तस्माद्दन्याः सर्वभूतरिचः सामानि जन्निरे छन्दाग्गुसि जन्निरे तस्मादजायत तस्मात् स्वा अजायन्त जे केचो भयादतः गावो हा जन्निरे तस्मात् जाता अजावयः तञ्जन्यम्बारे कि प्रोक्षन् पुरुगञ्जातमग्रतः तेन देवा अयजन्त साध्यानि कैश्च जेदत्पुरुखं व्यदधो कथिताभ्य कल्पयन् मुखं किमस्यासीत् किं बाहु किमूरुपादौ चेते ब्राह्मण समगमासीत् बाहुराजन्यः कृतः ऊरु तादस्यद्वैस्या पदभ्याग्गुशूद्रो अजायता चन्द्रमा मनसो जातचक्षोः सूर्यो अजायत श्रोत्राद्वायुष प्राण च मुखादग्निरजायता नाभ्या आसीदन्तरिक्षघोषितुनोद्योः समवर्तता पद्भ्यां भूमृदिशः श्रोता तथा लोकान् अकल्पयन्नादिपुरुषेण हविखा देवाजन्यमतन्वत वसन्तोस्यासीद्दाजङ्ग्रीह्म इदमः शरद्धविः सप्तास्यासन् परिदयस्त्रिः सप्तसमिधः कृताः देवाजद्दन्तन्वाना अवध्वन् पुरुगं भजोन्माजिन्नेन जन्मयजन्त देवास्तानि धर्माणि वर्तमान्यासन्न ते अनागं महिमानः सचन्त यत्र पूर्वे साध्याः सन्ति देवाः अद्भ्यः संवृतः पृथिवीरसा च विश्वकर्मणः समवर्तताग्रे तस्य तुष्टाभिददरूपमेति तन्मर्तस्य देवत्वमागानमग्रे वेदाहमेतं पुरुगं महान्तमादित्यवर्णन् तमसः परस्तात् तमेव विद्वातिमृतमेति नान्यः पन्थाभ्युद्यते यनाया प्रजापतिचरति गर्भे अन्तर्यायमानो बहुधा विजायते तस्य योनिं परिपश्यन्ति धीरा तस्मिन् हस्तस्त्रुवनानि विश्वाजो देवेभ्य आदपद्रजो देवानां पुरोहितः पूर्वोजो देवेभ्यो जातो नमो रुचाय ब्राह्मये रुचं ब्राह्मण जनयन्तो देवा अग्रे तद्ब्रुवन्नाजस्त्वैवं ब्राह्मणो विद्यतस्य देवा असन्वसे श्रीचदे लक्ष्मी च वदन्यावहोरात्रे पार्श्वे नक्षत्राणि रूपमद्विनो व्याक्तं माश्नन्निखाना मुम्मयिखाना द्रवलोकं मयिखाना हरिः ओं
आशुः सुदानो भृगवो नवेमो घना घना क्षोभनचरकनीनाम्ब संक्रन्दनो निमित एकवीरः ततघोषेण अदेत्साकमिन्द्रः संक्रन्दनेन निमिखेन दिशनुना दित्कारेण दिच्चबनेन दिशनुना तदीन्द्रेण जयत तत्साधवञ्जोदो नरैकोस्तेन वृष्ण सैकोस्तैः शनिखङ्गिबर्बसी सद्गोशिष्टा सयुध इन्द्रो गणेन सद्गुत्सोमपा बाहुसुर्धगदम्बा प्रतीताभिरस्ता बृहस्पते परिदीया रथेन रक्षोहा मित्राम् अपवादमानः प्रभञ्जनसेनः प्रवर्णोदिता जयन्नस्माकमेदवितारथनं वा बलविन्यस्तविरः प्रवीरः साधुवान् वादेशामानवग्रह अभिवीरो अभितवादो जाजयत्रमिन्द्रतमादितगोभिता गोत्रविदङ्गोभिदं वज्रबाहुञ्जयन्ता वज्रप्रमणन्तमोजसा विमग्गोजाता अनुवीराय त्वमिन्द्रगोचकायो अनुसग्गोरवध्वम्बा अभिगोत्राणि सासागाः मानोद् अभिगोत्राणि सासागाः मानोदयो वीरः दतमण्डुरेन्द्रः तुचवनः प्रतनाकाडयत्योस्माकगोसेन अवतु प्रयत्सु इंद्र आसान्नेता बृहस्पति दक्षिणाजन्यः पुरा एतु सोमः देवसेना नाम विभंजति नाजयन्ते नाम मरुतो जंतु ब्रह्म इंद्रस्य विष्णु वरुणचरान्य आदित्या नाम मरुताग्रसर्दौ ब्रह्म महावनसा भुवन जवानांगो गोदेवाना जयता मुदस्तात उद्धरेखयमगवन्नायुधान् त्वनाम मामका नाम मनागुसि उद्भद्रहन्बादिनां बादिनां रथानां जयतां जन्तु गोखाः अस्माकमिन्द्रः समर्थे कत्वादे कत्वा कञ्जा इगवस्था जयन्तु अस्माकं वीरा उत्तरे भवन्तु स्मा उदेव अवता हवेघु अमेखां तं प्रतिलोभयन्ति गृहाणाङ्गान्नवे परेहि अभिप्रेहि निर्दाः शोकैरन्देन मित्रास्तमसा चन्तम् अवशिष्टा परापत सर्वे ब्रह्म सद्गोचते गच्छा मित्रान् प्रकुर्वामि काङ्गञ्जनोचिकः प्रेता जयता नर इन्द्रो वः शर्मजचदोग्रा वा तन्तु बाहवो नादृख्या जता सता असौजासेना मरुतः परेखामविति न ओजसत्प्रथमान ताङ्गुहततमसा पप्रतेन जतामि अन्यो अन्नन्न जानन्न द्रवाणाः सम्पतन्ति कुमाराभिषिका इव तन्न इन्द्रो बृहस्पतिरादितिः शर्मजचतुर्वाः शर्मजचतु मर्माणि ते ब्रह्मणाच्छादयामि स्वस्वाराजामृतेनानुवस्तां मौरोर्भरियोर्वरुणस्ते कृतो जन्तन्द्वानुदेवा मदन्तु हरिः ॐ हरि ओं मा बिभ्राट भयते बदुदम नम्बदवा योरदादन्यापादा बविरुतं पातयूतो जो अभिरक्षा तत्मना प्रजाः पवकपुरुतात् विराजते उद्यञ्जात वेदसन्देवं वहन्ति केतवः दृशे विद्वायूर्जं मादेना पावकत्यजा पुरन्यन्तं जनावनो तं वरुण पश्यति देव्या बद्वर्जु आगतघोरतेन सुवज्वजा मधुवादिन्यघोषमञ्जाते तं प्रत्नदायं वेण चक्रं देवानां तम प्रतनता पूर्वता विज्वते मता ज्येष्ठतातिं बर्हि कद्गुसुर्विदं वा प्रतीचीनं प्रजनन्दो हसे धुनिमाजुञ्जयन्तमनुया सुप्रतसे अयं वेनश्चोदयत् प्रश्नगर्भात् ज्योतिर्जरायुरजसोऽभिमाने इममपाद्गुसङ्गमे सुवर्जस्य शिशुन्नपप्रावधिभिर्हन्ति चित्रं देवानामुदगाधनि कञ्चक्षुर् मित्रस्य वरुणस्याग्नेः अप्राध्यापा पृथिवी अन्तरिक्षगुसुवर्ज आत्मा जागतस्तस्तु गच्छ आन इडा भर्विदा ते सुसत्ति विश्वानरः सविता देव एतु अपि यथा जुबानो मत्सतानो विश्वं जगदपि पित्वेमनिका जादति कच्छ पितरन्नुदगा अभिसूर्य सर्वं तदिन्द्र ते वसे ताराण विश्वतरसतो ज्योतिकृदति सूर्या विश्वमाभासिरोतनं तत्सुवर्जस्य देवत्वं तन्मयि त्वं मद्या कर्तोर्विततग्गोसंजवाराजते दैत्तारिता सतस्तादात्रात्रि भासतनुते सिमस्मै तन्मित्रस्य वरुणस्याभितक्षते सूर्यो रूपाङ्कणोते द्योरूपस्ते अनन्तामन्याद्रुतसजपाजः कृष्णमन्यदरिता संवरन्ति मनमहाव असि सुवर्ज बडादित्य महाव असि महस्ते ततो महिमा पनसते धा देव महावसि वत्सुवर्ज सर्वसा महावसि तत्रा देव महावसि मन्नादेवानामसुर्यः पुरोहितो विवज्योतिरदाभ्यं मात्रायन्त इव सूर्यं विद्वेदीन्द्रसौख्यता पदोनिजान् वसूनि जाते जजमानायो सदा प्रतिभागन्नदीतिमार्या देवा उदिता सुवर्जस्य निरग्गुहसः वृता निरवद्याता तन्नो मित्र वरुणो मामहन्तामदितिः सिन्धुः पृथिव्यो उदयोः आकर्षणेन रजसा वर्तमानो निवेदयन्नमृतं मर्त्यञ्च हिरण्येन सवितारतेन देवो जाति भुवनानि पश्यन् हरि ओं
ओं भू ओं भुवा ओं स्वाहा ओं नमस्ते रुद्रमण्डव उदोदयगवे नमः बाहुभ्यामुदते नमः जाते रुद्रदिवादनोरघोरा पापकाजिनी दयानस्तन्वादन्तमया गिरिसन्ता विजागते जामिकों गिरिसन्तास्ते विवर्गतवेतिवाङ्गिरत्रतां गुरुमाहि घोषेः पुरुकं जगता शिवेन भजसात्वा गिरिसाचा बदामधि यथा नः सर्वमिज्जगत यक्ष्मद्घोषमेना असत अधिवोचतदिवक्ता प्रथमो तेभ्यो विगक आयुश्च सर्वाञ्जं भयं सर्वास्तजातु धान्योदराचि पराशुभम् असौ दस्ताम्रो अरुण उत बभ्रो मङ्गलः जय जय न गुरुद्रावेतो दिक्षुधृताः तातदो वैगा गुहेडैमहे असौ जो पत्रपतिनीलग्रीभोऽप्यलोहिता उतैनं गोपा अदृतरन्नदृतरन्नुदहार्जः सतिष्ठो मृडयाति नः नमोऽस्तु नीलग्रीवाय साद्राज्याय मीडुके अथो जे अचितत्वानो हन्तेभ्यो करन्नमः प्रमञ्जतन्नवानुत्तमुपयोरात्निर्जम्मा जायते दैगवः परादा भगवो पप विद्यन्दनो कप्रतिनो पिचल्यो वानवा उदाने दण्डस्य जायिगव आभूरस्य निकङ्गते जाते धर्मीरुष्णमाते पपोपते धनो तयास्मान् विश्वतस्त्वमयक्ष्मया परिभुजा परिते धन्वनो हेतिरस्मान् व्यणत्तु विज्वता अथो जैकुदिस्तवारेस्मन्निदेहितम् अवतद्यतनिष्वद्घोषात्राक्षतते कुदे नितीर्जदल्यानां मुखा शिवो नः सुमिना भव नमस्तायुधाय नाददारिणवेवाभ्यामुतते नमो बाहुभ्यां तवदन्वने मानो मान्तमुतमानोर्वगं मानक्षन्तमुतमानक्षितं मानो बदेः बदरं मोदमादरं मानः प्रियास्तनम्बोर्धरेरिकः मानसोके धनये मानायुगिमानो गौगमानो अद्वे गुरिकः मानो वीरानुद्रभाविनोपदीरे अभिमन्तादुतवद्वा हवामहे नमो हिरण्यवाहवेदेनान्यतिदान्तपतये नमो नमो विजयभ्यो हरिकेतेभ्यः पदूनां पतये नमो नमः दक्पञ्जराय द्विखीमते पत्तीनां पतये नमो नमो हरिकेशायोपवेदिने पुष्टानां पतये नमो नमो बबलुसाय व्याधिनेनां पतये नमो नमो भवते ते जगतां पतये नमो नमो रुद्राय तथाय चित्राणां पतये नमो नमः सूताय हन्ते पुनानां पतये नमो नमो रोहिता यस्तपतये वृक्षाणां पतये नमो नमो भुवन्तये वारिवृक्षताय कदीनां पतये नमो नमो मन्त्रिणे पाणिजाक्षाणां पतये नमो नमो चिरगोकाय क्रन्दयते पत्तीनां पतये नमो नमः कृष्णाय तयाधापतित्वनां पतये नमो नमः जामानय नभ्यादिनाभ्यादिनीनां पतये नमो नमो निगङ्गिने कगुवायस्तेनानां पतये नमो नमो निचेरवे परिचरायारण्यानां पतये नमो नमो भञ्जते परिभञ्जते स्थायूनां पतये नमो नमः इखुदि नमो नमो निखङ्गिन इखुदिमतिस्कराणां पतये नमो नमः त्रिकायभ्यो जिघाग्गुसद्भ्यो उष्णतां पतये नमो नमो सीमद्भ्यो नक्तन्तर्भ्यो विकृन्तानां पतये नमः उष्णीखिने नमो उष्णीखिने गिरिचराय कुलुञ्जानां पतये नमो नमः इगुमद्भ्यो धनवानेभ्यो नमो नमः आतनवानेभ्यः प्रतिददानेभ्यो नमो नमः आयस्सद्भ्यो सद्भिश्चवो नमो नमो विसृजद्भ्यो वितद्भिचवो नमो नमः सुपद्भ्यो जागद्भिचवो नमो नमः सयानेभ्यासीनेभ्यचवो नमो नमत्तिष्ठद्भ्यो धामद्भिचवो नमो नमः दवाभ्या तपापदिभ्यचवो नमो नमो द्वेभ्यो दपदिभ्यचवो नमो नमः आभ्यादिनेभ्यो विविध्यन्तेभ्यचवो नमो नमो गणाभिस्त्रिगुवातेभ्यचवो नमो नमो गणेभ्यो गणपतिभ्यचवो नमो नमो प्रातेभ्यो प्रातपदिभ्यचवो नमो नमो कृषेभ्यो कृतपदिभ्यचवो नमो नमो विरूपेभ्यो विरूपेभ्यचवो नमो नमः सेनाभ्यः सेनानिभ्यचवो नमो नमो रथेभ्यो रथेभ्यचवो नमो नमः त्रिभ्यः सङ्गृहीतृभ्यचवो नमो नमो महद्भ्योर्वकेभ्यचवो नमः नामत्तक्षभिर्दकारेभ्यचवो नमो नमः कुलालेभ्यः कर्मारेभ्यचवो नमो नमो निगादेभ्यः पुञ्जितेभ्यचवो नमो नमः स्वनिभ्यो मृगेभ्यचवो नमः शुभ्यः स्वपतिभ्यचवो नमो नमो भवाय च रुद्राय च नमः ध्रुवाय च वधुवतये च नमो नीलग्रीवाय च सिद्धिकण्ठाय च नमः कापर्दिने च विक्तकेशाय च नमः सहस्राक्षाय शतधन्वने च नमो गिरिजयाय च श्रीविष्टाय च नमो मीनृष्टमाय च कुमते च नमो रस्वाय च वामनाय च नमो बृहते च परिखीयसे च नमो वृद्धाय च भृते च नमो ग्राय च प्रथमाय च नमः आसवे च धीराय च नमः शीघ्राय च शीघ्राय च नमः ऊर्म्याय